नमो नमः सरल संस्कृत शिक्षणे भवतां स्वागतम् अधुना वयं पठ धातोः लंग लकार रूपाणि पठामः पठ धातुः व्यक्तायां वाचि इत्यर्थे अस्ति इत्युक्ते पढ़ना इति हिंद्यर्थः टु रीड इति आंग्लार्थः आयान्तु रूपाणि पश्यामः पठ धातुः से परस्मैपदम् अपठत् अपठताम् अपठन् अपठः अपठतम् अपठत अपठम् अपठाव अपठाम अस्माभिः लङ् लकार रूपाणि पठितानि सरलतया संस्कृतं पठितुम् अस्माकं www.learntheeasywaysanskrit.in इति जालपुटम् अनुसरन्तु अन्यानि रूपाणि पठितुम् अस्माकं यूट्यूब चैनल सब्सक्राइब कुर्वन्तु पुनर्मिलामः धन्यवादः